जय श्री राम जय हनुमान संकट मोचन कृपानंद, जय श्री राम जय हनुमान संकट मोचन कृपानंद। एक उन्दे दुसार धबलाया, सुबह बताया बिना बरदंडित कराया, श्वेत पद्माष्टा या ब्रह्मा जो शंकरी सामांग पातु सरस्वती भगवती निषेधंत्र। ओम श्री परमात्मा, ओम श्री परमात्मा, ओम श्री परमात्मा, ओम श्री परमात्मा। जय हिंद, जय भारत। आप सबका स्वागत है। मैं रामनेश शाह आप लोगों से निवेदन करता हूँ कि चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, दानवता को जो नष्ट करे उसके साथ, ज्ञान के साथ, विज्ञान के साथ, बुद्धि के साथ, विवेक के साथ, संस्कृति के साथ, संस्कार के साथ, सभ्यता के साथ हम लोग खड़े थे, खड़े और खड़े रहेंगे। हम रहें या ना रहें, ये राष्ट्र रहनी चाहिए। हम रहें या ना रहें, सत्य रहनी चाहिए। हम रहें या ना रहें, सनातन रहनी चाहिए। हम रहें या ना रहें, धर्म रहनी चाहिए। धर्म एक था, एक है और एक ही रहेगा। धर्म कभी दूसरा हो ही नहीं सकता है। शुरू करते हैं आज हम लोग। दुर्गा सप्तशती पाठ का अततंत्रो देवी सूक्तम। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृतिभद्राय नियताः प्रणताः अष्टमतां रौद्राय नमो नित्याय गौर्ये धात्रे नमो नमः। ज्योतिरस्तोत्रं चेन्दुरूपिण्ये सुखाय सततं नमः। कल्याणाय प्रणताः बुद्धे सिद्धे कुर्मो नमो नमः। नैषिते भ्रूहृतां लक्ष्मण्ये सर्वाण्येति नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्याय तथे कृष्णायै दुर्मायै सत्तं नमः। अतिसौम्यातिरुद्राय नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्ये नमो नमः। या देवी सर्वभूतेषु विश्वमायेति सविता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेति विद्यते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु नन्द्रारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु धारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सच्छारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुधारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु प्रतिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तरूपेण संस्था नमस्तस्यै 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 नमो नमः। इन्द्राणि मधित्राणि भूतानां चाकुलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चित्ररूपेण या ते स्था नमस्तस्यै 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 नमो नमः। असुधासुरे सर्वं संसारं तासुरेन्द्रिसेविता करोति सा नः शुभहेतुरीश्वरी शुभानि भद्राणि भयन्तुं चापदः। यासां प्रतं चौददेतु तापितो रश्मा भ्रीषा च सुरैर्मस्य या च स्मिता तच्छन् हन्ति न। सर्वापदो भक्तिमूर्तिभिः। ओम श्री परमात्मने नमः। भगवान की कृपा से ये दुर्गा सप्तशती का जो पाठ है, इसको सुनने से आपका जीवन में जो भी दुख दर्द परेशानी है सब दूर हो जाएगा। और इसे बार बार सुने, जितनी बार हो सके सुने। और क्योंकि ये शरीर, इसमें सब कुछ होती है, दुर्गुणों का खान है हमारे शरीर, और इस दुर्गुणों को खान को दूर करती है ये दुर्गा सप्तशती का पाठ। सबसे महत्वपूर्ण है। वैसे तो इसमें सब कुछ महत्वपूर्ण ही है, लेकिन अर्थ तंत्रोक्त देवी सूक्तम सबसे महत्वपूर्ण है। ये एक तरह से संजीवनी बट्टी की तरह, संजीवनी ज्ञान की तरह है। इसका बार बार सुने, इसका लाभ उठाएं। जय श्री हरि, जय श्री हरि, जय माता जी। प्रेम से बोलिए हर हर महादेव। जय हो श्री हरि।